ओम भलो दक्षिणा पचामि ओम भगवतः ओम सर्वदेवतादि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 देव
पुत्रं ममो वार्तादृतक्षेद्वरं श्रीगणेश्वरप्रीत्यर्थम् ओम तच्चन्यो राहुणी वहे गातं दिग्गज गातं दिग्गवते ओम देवी सुस्तवान् घोरपञ्चगान्ततले ओम सहस्रशीर्षं देवं विश्वाक्षं विसुजं भवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वदपरमान्यक्षं विश्वं नारायणपरं विश्वमेवेदं वर्षं तद्विश्वं सहस्रगुंजमस्थितं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरोध्याताध्यानं नारायणपरः नारायणपरं ब्रह्मत्वं नारायणपरः यच्च किञ्चकस्तर्वं दशरेद्वाम् अन्तस्येतिभूतेष्यां त्वं यज्ञस्थं मकारस्त्वं ब्रह्मत्वं विष्णुत्वं प्रजापतिः तं तदा पूर्धोति ऋतौ अमृतं ब्रह्मवत्सवस्तिरां राजाय प्रसिद्धिसाहिनी नमो वयं वैश्रवणाय कुर्महे तां देकान्तामकामाय वत्यं कामेश्वरवैश्रवणदातु कुबेराय वैश्रवणाय महाराजाय नमः श्री यशसान्दिताय नमः फलपञ्चामृतस्नानान्तरं शुद्धोदकस्नानं समर्पयामि ॐ तच्छन्यो राहुलिमहे गातं जिज्ञास गातं जिज्ञवते तस्मानन्दमामापो तस्मानन्दमामापोषयाजकापोषसाग्रहम् ॐ अर्धिष्ठामर्धिष्ठां मन्यपदिष्ठामण्डोते जपते जष्टन्तां प्रसन्नास्ते भवं तदन्नास्पद्वितति ॐ सर्ववर्णी श्रीमहाऋषितविद्महे ॐ पापो विष्टावगोवः दानवोऽर्थे ददातनां महेरणायुतच्छते देवस्यतमूर्धः तस्यावादि उषधी लोमातरः तस्मानन्दमामापो यश्चक्रगायजनताम् आपो दिनकादिनः फलवक्षाणान्तरं शुद्धोदकस्नानं समर्पयामि ॐ सहना भवतु सहनौ पुनः वीर्यं करवावहै तेजस्विनावतीतमस्तु मा वद्विषावहै ॐ